ततो निदहाति वेदः सनः पश्यदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् भैरोचनीम् कर्म फलेषु जुष्टाः दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः पूश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय शम्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरिदाति वर्षि अग्ने अग्निवन्मनसा गृह्णानोऽस्माकम् बोध्य पिता तनूनाः कृतनाजितगुम् सहमानमुग्रमग्निगुम् भुवेम परमात् सदस्तात् स नः पश्यदति दुर्गाणि विश्वाशामद्देवो अतिदुरिदात्यग्निः प्रत्नोषिकमीढ्यो अध्वरेषु सना च होतानव्यश्च सत्सि स्वाञ्चाहाग्ने तनुवम् पिप्रय स्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्रविष्णोरनु सञ्चरेम नाकस्य पृष्टमभि संवसानो वैष्णवी लोक इह मानयन्ता कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गि प्रचोदया